नीलं हस्तमात्र सीताम्बरं श्वेतं दिबाहुं वरदं दक्षिणां स्वागते हेतरं दशत्र श्वेतवद्भक्तविजन्तमादिदैवतं जलोपत्यादिदैवं च सूर्यस्य माहवहे तथा ॐ ऐं क्लीं क्षमावै नमः नमः एतत् पुष्पम् ॐ ऐं क्लीं क्षमावै नमः नमः धूप ऐं क्लीं क्षमावै नमः नमः एतदीप ऐं क्लीं क्षमावै नमः नमः एतन्न नैवेद्यं निवेदयामि ऐं क्लीं क्षमावै नमः नमः ॐ दिव्यशङ्खतुषाराभ्यां क्षीरदर्णवसमोभं नमामि शोचिनां भक्ता सम्भरमुकुटभूषणम् ऐं क्लीं क्षमावै नमो नमः ॐ आवन्त्यां क्षत्रियां रक्तमेशस्तु चतुर्लिङ्गम् आरक्तमल्लवासनं भारतं भज्रं चतुर्भुजं दक्षिणार्धक्रमाशक्तिवरभयो गदाकरं वादित्याभिमुखं देवं तद्वद्देव समादवेत् स्कन्धादिदैवत्यं भौमं क्षितिवत्यादिदैवोत्तमम् ॐ हुं श्रीं मङ्गलाय